पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः संपूर्ण विश्वे संस्कृतस्य प्रचाराय प्रसाराय बद्धादराः उत्कल मातुः योग्यतम दायादाः व्यासश्री परिवारस्य प्राणभूताः विद्वांसः अस्माकं सर्वेषां प्रियतमाः अस्माकं सभापतयः महामान्याः आचार्याः हरे कृष्ण सत्पथि महोदयाः अद्य सौभाग्यात् अस्माभिः सह समवेताः सन्ति श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य वरिष्ठाः शाब्दिकाः आचार्याः पूर्णचंद्र पाढ़ी महोदयाः संयोजकत्वेन अस्माकं प्रिय भ्रातृवर्याः प्रशांत कुमार महला महोदयाः रायगंज विश्वविद्यालयस्य दुर्गा शरण रथ महोदयाः केंद्रीय संस्कृत विश्वविद्यालयस्य राजीव गांधी परिसरस्य नान्दीवाक्यम् उपस्थापयितुं समागताः। अन्येपि बहवः विद्वांसः ये तावत् संस्कृतस्य कृते दत्तप्राणाः सन्ति। येषाम् अहर्निशं चिन्तनं संस्कृतस्य विकासे राष्ट्रस्य विकासः राष्ट्रस्य कृते यदि किमपि कर्तव्यमस्ति तर्हि संस्कृतमाध्यमेन वयं करिष्यामः। एतादृशाः अस्माकम् अतिप्रियाः गोपाल कृष्ण पाढ़ी महोदयाः हरिहर दास महोदयाः अस्माकं भगिनी गंगाधर मेहर विश्वविद्यालय से डॉक्टर सुनेली देई महोदयाः गवेषिका फरीदा मोल्ला महोदयाः डॉक्टर नकुल महोदयाः अन्येपि बहवः विद्वांसः अत्र सन्ति। बहवः विद्वांसः अपि यूट्यूब माध्यमेन संयुक्ताः सन्ति। मन्याः वयं जानीमः संस्कृतस्य विकास नाम संस्कृतस्य गवेषणा क्षेत्रे विकासः। एतदर्थं संस्कृत गवेषणाधारा केवलं काव्य क्षेत्रे इति विषयम् उररीकृत्य अस्माभिः शतव्याख्यानानि आयोजयितुं संकल्पः कृतः। तस्य संकल्पस्य षष्ठीतमं व्याख्यानम् अद्य भवति। अस्माकम् उत्कलस्य वरपुत्राः भवन्ति यतिराज बसु महोदयाः। तेषां यतिराज बसु महोदयानां कृतिषु गवेषणाधारा कथं स्यात् केन उपायेन तत्र गवेषणं स्यात् केन उपायेन तस्य कृतिषु वयं तावत् समाजस्य उन्नतिं कर्तुं प्रभवामः तस्मिन् विषये अद्य उपस्थापयिष्यन्ति अस्माकम् अतिप्रियः आचार्य श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य व्याकरण विभागस्य आचार्यः पूर्णचंद्र पाढ़ी महोदयाः अस्माकम् अनुरोधं स्वीकृत्य समागताः सन्ति। संयोजनार्थं समागताः सन्ति अस्माकं प्रशांत कुमार महला महोदय। इमे शाब्दिकाः अपि अलङ्कारिकाः तलस्पर्शि विद्वांसः जगन्नाथ संस्कृत विश्वविद्यालयस्य सूर्यतुल्याः विद्वांसः इदानीं रायगंज विश्वविद्यालये कार्यरताः सन्ति। तत्रैव अध्ययनं जगन्नाथ विश्वविद्यालये अत्र रायगंज विश्वविद्यालये तेषां तु अध्यापनं। रथ महोदयाः सन्ति दुर्गाशरण रथ महोदयाः तेपि तिरुपति क्षेत्रे अध्ययनं कृत्वा अस्माकम् उत्कलस्य एव विद्वांसः ते तत्रैव तिष्ठन्ति इदानीं राजीव गांधी परिसरे। अतएव चिन्तयन्तु उत्कलस्य च संस्कृतं मधु वर्तते। संस्कृते या गतिः उत्कलस्य सा गति अद्य अस्माकं सविधे समुपस्थिता। अतएव उत्कलीयानां यत् अवदानं तस्मिन् विषये पर्यालोचनम् अद्य भविष्यति। ब्रह्मपुर मण्डलस्य बहवः विद्वांसः सन्ति तेषां विषये पर्यालोचनम् इदानीं भविष्यति। अद्य तु नान्दी वाक्यत्वेन पूर्णचंद्र पाढ़ी महोदय यतिराज बसु महोदयानाम् उपरि पर्यालोचनं करिष्यन्ति। तदनन्तरम् अनन्तप्रसाद त्रिपाठी महोदयानाम् अनन्तरं त्रिपाठी महोदयानां गौरी कुमार ब्रह्मा महोदयानाम् अन्येपि बहवः विद्वांसः तत्र सन्ति तेषाम् उपरि पर्यालोचनं स्यात्। अस्तु इदानीम् अहम् अनुरुन्धे दुर्गाशरण रथ महोदयः आदौ नान्दीवाक्यम् उपस्थापयतु वैदिकं नान्दीवाक्यं तदनन्तरम् अस्माकं प्रशांत कुमार महला महोदय कार्यक्रमं संयोजयन्तु। धन्यवादाः। जयतु भारतं जयतु संस्कृतं। दुर्गा
दुर्गासनं पानो विदथे सुजग्मायः अग्निजिह्वामनावस्फूरा चक्षसो विषवे नो देवा अवसागमन्निहा भद्रं कर्णेभिः शृणुयाम भद्रं पश्येमाक्षुर्यजत्राः स्थिरैरङ्गैस्तुष्टवाग्नोऽसस्तनोभिर्व्याशेम देवहीतं यदायुः शतमिन्नो शरदो अन्ति देवायत्रा नश्चक्राजरशन्तनूनाम् पुत्राशो यत्रा पितरो भवन्ति मानो मध्यारीरिषतायुर्गन्तोः अदेतिर्द्यौरदेतिरन्तरिक्षमदेतिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदेतर्जातमदेतर्जनित्वम् हरिः ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। अयिमान्यः महर्षि राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः अंशभूतस्य कार्यक्रमस्य अर्वाचीन काव्य विमर्श इत्याख्यस्य कार्यक्रमस्य सभापति महोदयाः अस्माकं समेषां गुरवः प्रातस्मरणीयाः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतमातुः योग्यपुत्रेषु अन्यतमाः विश्वायनं भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः अस्माकं समेषां प्रेरणादातारः भवन्ति अस्माकम् आचार्याः हरेकृष्ण सत्पथि महोदयाः जेषाम् आशीर्वादेन जेषाम् अनुकम्पया अयं कार्यक्रमः प्रचलति तेषाम् आदौ व्यासश्री परिवार पक्षतः स्वागतं करोमि अत्र कार्यक्रमेऽस्मिन्। भवन्तः जानन्ति ते सदैव कार्यव्यस्ताः सन्ति। न केवलम् उत्कल प्रदेशे समग्रे भारतवर्षे विश्वेस्मिन् विश्वे ते संयोजिताः सन्तः संस्कृतस्य प्रचाराय प्रसाराय वा संस्कृत छात्राणां कथम् उन्नतिः भविष्यति तदर्थं ते यतमानाः सन्ति। इति हेतोः ते कार्यव्यस्ताः सन्ति तथापि अस्माकम् आमन्त्रणं स्वीकृत्य अस्माकं कार्यक्रमे ते सदैव यथासमयम् उपस्थिताः भवन्ति। इति हेतोः तेषां महोदयानां कार्यक्रमस्य प्रारम्भे स्वागतं करोमि। तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः भवन्तः सर्वे जानन्ति ते भवन्ति प्रसिद्धाः आलङ्कारिकाः साहित्यशास्त्रेषु कृतभूरि परिश्रमाः आशु कवयः छात्राणां कृते दत्तप्राणाः छात्रवत्सलाः छात्राणाम् उपकारार्थं ते सदैव यतमानाः सन्ति। भवन्तः सर्वे जानन्ति अस्य कथनस्य आवश्यकता नास्ति यतोहि प्रतिरविवासरं ते छात्राणाम् उपकारार्थं नूतनं कार्यक्रमं नीत्वा अत्र उपस्थिताः भवन्ति। भारतवर्षस्य तत्र विदुषः आहूय अत्र छात्राणां कृते तत्र गवेषणा विषयकं कार्यक्रमं ते उपस्थापयन्ति यथा छात्राः गवेषणायां रुचिः तत्र प्रदर्शनं करिष्यन्ति। इति हेतोः तेषामपि व्यासश्री परिवार पक्षतः कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि साधुवादं कृतज्ञतां च विनिवेदयामि। अद्य कार्यक्रमस्य ये भवन्ति आधारपुरुषाः ते भवन्ति अस्माकं समेषां परिचिताः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य व्याकरण विभागस्य तत्र वरिष्ठाः पूर्णचन्द्र पाढी महोदयाः ते अद्य अस्माकम् आमन्त्रणं स्वीकृत्य अत्र संयोजिताः सन्ति अत्र उपस्थिताः सन्ति। ते अद्य आलोचयिष्यन्ति अस्माकम् उत्कल प्रदेशे जे तावत् वरिष्ठाः कवयः सन्ति विद्वांसः सन्ति तेषु जतिराज बसु महोदयाः भवन्ति अन्यतमाः। जतिराज बसु रचनासु तत्र गवेषणाधारा अस्मिन् वा इमं विषयम् आधारीकृत्य ते अद्य आलोचनं करिष्यन्ति। इति हेतोः व्यासश्री परिवार पक्षतः तेषां स्वागतं करोमि तेषाम् अभिवन्दनं करोमि। अत्र
कार्यक्रमस्य प्रारम्भे ये प्रतिरविवासरम् आगत्य मङ्गलाचरणं कुर्वन्ति ते भवन्ति मम कनिष्ठ भ्रातृकल्पाः दुर्गाचरणरथमहोदयाः। इदानीं ते शृङ्गेरी निवासिनः सन्ति, कार्यव्यस्ताः सन्ति, तथापि कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं ते प्रतिरविवासरं कार्यक्रमस्य प्रारम्भे अत्र मङ्गलाचरणम् उपस्थापयन्ति। इति हेतुः तेषां महोदयानामपि अत्र स्वागतं करोमि कार्यक्रमस्य प्रारम्भे। पुनश्च अस्माकं कार्यक्रमं सफलीकर्तुम् अस्माभिः सह ये विद्वांसः ये तावत् गवेषकाः आचार्याः संयोजिताः सन्ति तत्र तेषु भवन्ति अद्य अस्माभिः सह संयोजिताः सन्ति डॉक्टर नकुल साहू महोदयाः, गंगाधर मेहर विश्वविद्यालयतः डॉक्टर सुनेली देई महोदया, गुर्जर प्रदेशतः संयोजिताः सन्ति डॉक्टर प्रीति पुजारा महोदयाः, गवेषिका फरीदा मोल्ला महोदयाः। पुनश्च अत्र अस्माभिः सह संयोजिताः सन्ति केरल प्रदेशतः नारायणन नंबोदरी महोदयाः, अरुणिमा शर्मा महोदयाः संयोजिताः सन्ति आसाम प्रदेशतः, रायगंज विश्वविद्यालयतः अतिथि अध्यापकाः डॉक्टर हरिदास सूत्रधर महोदया अत्र पटले संयोजिताः सन्ति। एतेषां समेषां व्यासश्री परिवार पक्षतः अहं स्वागतं करोमि। भवन्तः जानन्ति अस्माकम् आचार्याः अस्माकं सभापतयः ते कार्यक्रमस्य प्रारम्भे अस्माकं कृते समेषां कृते आशीर्वाद पुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं रहस्यं बीजम् अस्य विषयस्य ते उपस्थापयिष्यन्ति। अनन्तरम् अस्माकं आधारपुरुषाः तेषां भाषणम् उपस्थापयिष्यन्ति। इति हेतोः अहम् अनुरुन्धे आचार्यान् हरेकृष्ण सत्पथी महोदयान् अस्य कार्यक्रमस्य रहस्यम् उद्देश्यं प्रतिपाद्य अस्माकं समेषां कृते आशीर्वचनं प्रयच्छन्तु इति। आचार्याः। धन्यवादाः महला महोदयाः, सर्वेभ्यः नमो नमः। बुद्धेश्वर महोदयाः उपस्थिताः सन्ति, तैः अस्माकं व्यासश्री परिवारस्य प्रसंगे बहु उक्तं। बहवः विद्वांसः कनिष्ठाः वरिष्ठाः प्रवीणाः तरुणाः विद्यार्थिनः अनुसन्धातरः अस्माकं परिवारेण सार्धं संयुक्ताः सन्तः उपकृताः भवन्ति इति बुद्धेश्वरेण यः सन्देशः प्रदत्तः सः अस्माकं सर्वेषां कृते प्रेरणाप्रदायकः उत्साहजनकः भवति। अस्माभिः न केवलम् आलोचनाचक्रमत्र अनुष्ठीयते अपितु एक ज्ञानयज्ञः एव। तस्मिन् ज्ञानयज्ञे भारतवर्षस्य कोणानुकोणेभ्यः विद्वांसः आगत्य आहुतिमेव प्रददति। जा अग्नेः जा शिखा उद्भासिता भवति सा तु ज्ञानाग्नेः एव शिखा भवति। ज्ञानस्य एव शिखा, ज्ञानालोकस्य शिखा, तया शिखया अस्माकं सर्वेषां यत् अन्तर्गतं तमः विद्यते, अंधकारः अस्ति, सः अंधकारः दूरीभूतः भवति। अतः व्यासश्री परिवार पक्षतः यः कार्यक्रमः क्रियते, अयं कार्यक्रमः न केवलं राज्यस्तरीयः वा जातीयस्तरीयः, विश्वस्तरीयः कार्यक्रमः। तेन मानव समाजस्य विशेषतया महान् उपकारः भवति। अस्माकं कार्यक्रमस्य मुख्यं लक्ष्यं भवति यत् अस्माकं भारतवर्षस्य या संस्कृति परंपरा वा यत् ऐतिह्यं गौरवं सौरभं वैशिष्ट्यं यत् किमपि विद्यते तेषां सर्वेषां तत्त्वानाम् आधारभूतं भवति अस्माकं शास्त्रं। प्राचीनं शास्त्रं भवतु, नव्यं शास्त्रं वा भवतु, पुरातनं वा भवतु। अतः पुरातन शास्त्रेषु वा नव्य शास्त्रेषु भारतवर्षस्य यत् गौरवं वा अस्माकं राज्यस्य यत् गौरवं वा विश्वबन्धुत्वस्य यत् परिकल्पनं कृतं तद् यदि जनानां समक्षम् आगच्छति तेन जनाः अनुप्राणिताः भविष्यन्ति।
अस्माकं वचनं प्रामाणिकं कर्तुं वयं सर्वदा वाञ्छामः यत् तत्तु शास्त्रसम्मतं भवेत्। शास्त्रमेव प्रमाणं, सर्वश्रेष्ठं प्रमाणं भवति। तत् व्याकरणं भवतु, शिक्षा भवतु, कल्प भवतु, छन्द भवतु, निरुक्तं भवतु, ज्योतिषं भवतु, उपनिषद भवतु, वेदः भवतु, वेदान्तः भवतु वा आधुनिक युगे अपि जानि जानि शास्त्राणि काव्यानि विरचितानि भवन्ति। संस्कृत भाषया विरचितम् एकं शास्त्रं महत्तरं प्रामाणिकं शास्त्रं भवति। कुतः इदं शास्त्रं संस्कृतेन एव लिखितं। जनानाम् आदरः विद्यते, सम्मानभावः विद्यते संस्कृत भाषां प्रति। अतः यः संस्कृतेन किमपि कथयति, संस्कृतस्य श्लोकम् उदाहरणत्वेन उपस्थापयति, सः सभासु भवतु वा स्थानान्तरे भवतु सम्मानितः भवति। जनाः तं ज्ञानिनम् इति चिन्तयन्ति। अतः तस्य ज्ञानस्य प्रचारार्थं, परम्परायाः प्रचारार्थं, शास्त्रीय प्रमाणस्य प्रचारार्थम् अस्माकं इयमेव परिकल्पना। व्यासः सर्वेषां शास्त्राणां गंगोत्रीस्वरूपः, उद्भवस्थलस्वरूपः एव व्यासः। यद्यपि तेन ब्रह्मसूत्रं, महाभारतं वा अष्टादश महापुराणानि वा उपपुराणानि तेन लिखितानि, तथापि अस्माकं परम्परायाम् अयमेव विश्वासः अस्ति यत् व्यासः सर्वेषां शास्त्राणां संकलकः, रचयिता एव भवति। व्यासः भगवान् ब्रह्मा, भगवान् विष्णु ब्रह्मा, भगवान् महेश्वरः, अचतुर्वदनो ब्रह्मा, द्विबाहुरपरो हरि, अभाललोचनः शम्भो भगवान् बादरायणः। बहूनि आलोचनाचक्राणि अस्माभिः अनुष्ठितानि। येषु आलोचनाचक्रेषु अस्माभिः पुरातनशास्त्राणां विषये आलोचनं कृतं। सम्प्रति तु अस्माकं विद्यते आधुनिकशास्त्राणां कृते। अद्य ये आधारपुरुषाः सन्ति ते अस्माकं सर्वेषाम् अभिनन्दनीयाः, अभिवादनीयाः, नमस्याः, प्रणम्याः। ते ज्ञानवृद्धाः भवन्ति। पूर्णचन्द्र पाढ़ी महोदयाः ते आचार्याः। श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य व्याकरण विभागस्य महान्तः आचार्याः ते भवन्ति। ते अद्य जतिराज बसु कृतिषु गवेषणाधारा, जतिराज बसुना यथा उक्तम्, अस्माकं राष्ट्रस्य गौरवभूताः ते विद्वांसः भवन्ति, कवयः भवन्ति, आलङ्कारिकाः भवन्ति, वैयाकरणाः भवन्ति, विभिन्न शास्त्रेषु कृतभूरि परिश्रमाः ते भवन्ति। केवलम् उत्कल प्रदेशे एव कविराज, जतिराज इति उपाधयः उपलभ्यन्ते। कविराज विश्वनाथ महापात्र, कविराज रघुत्तम तीर्थ, तथैव जतिराज, जतिराज ते तपस्विनः, मनस्विनः, जतिशेखराः भवन्ति। अतः तेषां रचनासु गवेषणाधारा, आधुनिक कृतिषु गवेषणाधारा, संस्कृत रचनासु अनुसंधान पद्धति, अनुसंधान धारा, ट्रेंड ऑफ द रिसर्च ट्रेंड कथं प्रचलति, अनुसंधानस्य का दशा विद्यते, का च दिशा भवेत्, का अवस्था इतः पूर्वम् आसीत्, एतत् सर्वं यदि अस्माभिः विविच्यते तर्हि अस्माकं दृष्टिः केवलं सीमिता न भवति, सीमातीता भवति। अनुसंधानस्य परिसरः व्यापकः भवति। वयं सर्वदा वाञ्छामः यत् अस्माकम् अनुसंधानस्य परिसरः सीमातीतः भवतु। हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम्, यत् सत्यमद्य पिहितम् अपिहितम् एव विद्यते, गुप्तं गोपनीय रूपेण विद्यते। सत्यस्य उद्घाटनम् अस्माभिः सर्वैः करणीयम्। तदर्थम् अनुसन्धानम् आवश्यकम्, गवेषणा आवश्यकी भवति। अतः सत्यस्य समुद्घाटनार्थं
अनुसंधान धारायाः परिवर्तनम् आवश्यकम्। कया दिशा एव कया दिशा अस्माभिः अनुसन्धानं कर्तव्यं, तेन च कवेः वा लेखकस्य वा तत्र यः विद्वान् शास्त्रकारस्य रचनाकारस्य मनसि यत् तत्त्वं विद्यते अन्तर्निगूढ तत्त्वं, तस्य तत्त्वस्य आविष्करणम् अस्माभिः कथं कर्तुं शक्यते, पुनः तत् तत्त्वं निगूढं तत्त्वं कथं समाजस्य उपकाराय प्रकल्पते, तत् सर्वम् अस्माभिः विवेचनीयम्। एतदर्थं व्यासश्री परिवारस्य परिवारपक्षतः अयमेव अभिनव प्रयासः। न केवलं भारतवर्षे अपि तु विश्वस्मिन् अपि विश्वे अहं न चिन्तयामि यत् एतादृशः कार्यक्रमः केन व्यक्तिविशेषेण भवतु वा संस्थाविशेषेण भवतु अनुष्ठीयमानः अस्ति। कुर्वन्ति बहवः आलोचनाचक्रस्य आयोजनं कुर्वन्ति, अनुष्ठानेषु भवति, किन्तु निरर्गलतया निर्विघ्नतया धारावाहिकतया यथा ज्ञान गंगा प्रवहमाना अस्मान् सर्वान् पुनाति, तथैव इयम् आलोचना चक्रस्य धारा धारावाहिकतया प्रवहिता प्रवाहमाना सति अस्माकं सर्वेषाम् अंतःकरणं पवित्रितं करोति, सर्वेषां तरुणानां प्रवीणानां विदुषाम् उत्साहजनकं भवतु। पूर्णचंद्र पाढ़ी महोदयेभ्यः अहं सादरं सानन्दं शान्तरं सश्रद्धं च अभिनन्दनम् अभिवादनं करोमि, स्वागतं सुस्वागतं करोमि। तादृशः विद्वांसः अस्माकं भारतवर्षस्य गौरव सौरभ वैभव रक्षकाः एव भवन्ति। अद्य ये उपस्थिते आधार पुरुष रूपेण अस्माकं कृते यत् कथयिष्यन्ति, अस्माकं तदेव सम्पत्तिः, सा एव सम्पत्तिः एव भविष्यति। शिक्षा एका जीवन व्यापिनी प्रक्रिया, न हि सर्वः सर्वं वेत्ति। अतः ये अत्र योगदानं कुर्वन्ति तेषां कृते मम इदं विनम्रं निवेदनं, भवन्तः सावधानतया शृण्वन्तु। पाढ़ी महोदयाः विद्वांसः भवन्ति, अनुसन्धातारः भवन्ति, गवेषकाः भवन्ति, शिक्षा प्रशासकाः भवन्ति, अनुभवः अस्ति तेषां भाषणम् उपस्थापनं भवन्तः सर्वे शृण्वन्तु। कच्चिदेतत् श्रुतं पार्थ त्वया एकाग्रेण चेतसा, अतः एकाग्रेण चेतसा भवन्तः शृण्वन्तु, तेन अस्माकं सर्वेषां मङ्गलं भविष्यति। अस्माकं अध्ययन अध्यापन अनुसंधान पद्धतिषु परिवर्तनम् आगमिष्यति। अतः तेभ्यः साधुवादं विनिवेद्य अभिनन्दनं विनिवेद्य ये च अस्माकं विद्वांसः श्रुतः सहृदयाः मित्राणि अत्र उपस्थिताः सन्ति, तरुणाः कनिष्ठाः वरिष्ठाः विद्वांसः, तेभ्यः भूयो नमो वाकं विनिवेद्य सर्वेभ्यः अनुसन्धातृभ्यः जिज्ञासुभ्यः शुभाशीर्वादं प्रदाय विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। वयं कृतकृत्याः आचार्याः, भवताम् इयं प्रेरणा अस्माकं कृते सदैव अग्रे गन्तुम् उत्साहं दास्यति। इति हेतोः व्यासश्री परिवारपक्षतः भवतां चरणकमलयोः नतिततिः विनिवेदयामि। अत्र भवन्तः यथा संस्कृतभाषायाः वैशिष्ट्यं प्रतिपादितवन्तः अस्माकं गवेषकाणां कृते महान् उपकाराय भविष्यति। अस्माकं उत्कलप्रदेशे ये तावत् अर्वाचीन कवयः सन्ति, तेषु कविषु अस्माकं गौरवभूताः, राष्ट्रस्य गौरवभूताः भवन्ति जतिराज बसु महोदयाः। कया दिशा अनुसन्धानं कर्तव्यं, काव्यकारस्य मनसि यत् निगूढं तत्त्वं वर्तते तस्य उद्घाटनं कृत्वा जगत् कल्याणाय समाज कल्याणाय अस्माकम् इयं प्रचेष्टा वर्तते। भवन्तः उक्तवन्तः व्यासश्री परिवारस्य इयं प्रचेष्टा
समाज कल्याणाय संस्कृतस्य उन्नतये एव भवति इति भवन्तः सर्वे जानन्ति यथा अस्माकं सभापतयः उक्तवन्तः इति हेतोः अस्माकं सभापतीनां कृते व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। इदानीं समयः सञ्जातः। भवन्तः जानन्ति शतकाव्य व्याख्यानमालायाः अङ्गभूतः इदानीम् अर्वाचीन काव्य विमर्शः इति कार्यक्रमः प्रचलति। अस्मिन् कार्यक्रमे तत्र जे तावत् भारतवर्षे अर्वाचीन कवयः सन्ति तेषां काव्यकृतिषु गवेषणाधारा इति कथं गवेषणा कथं छात्राः कर्तुं प्रभवेयुः अस्मिन् विषये आलोचना प्रचलति। अद्य अस्माकं यः विषयः वर्तते जतिराज बसु इमे भवन्ति उत्कलीयाः। अस्मिन् वा एतेषां विषये अस्माकं समन्वयकाः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः किञ्चित् उक्तवन्तः। वयम् अग्रे गत्वा शृणुमः। अतः सर्वे आगच्छन्तु। इदानीम् अस्माकम् आधारपुरुषाः ये भवन्ति पूर्णचन्द्र पाढी महोदयः तेषां मुखारविन्दात् वयं शृणुमः जतिराज बसु रचनासु गवेषणाधाराः। महोदय नमो नमः। प्रणमामि सर्वेभ्यः। मम प्रणमाञ्जलि। आधारे लिंगनाभौ हृदय सरसिजे कंठदेशे ललाटे द्विपत्रे षोडशारे द्विदशशतदले द्वादशार्थे चतुष्टे भाषान्ते नाळमध्ये डफकक्षयिते कंठदेशे स्वराणां हंख्यं तत्त्वार्थयुक्तं सकलदलगतं वर्णरूपं नमामि। मान्याः उपस्थिताः सज्जनाः विद्वांसः शास्त्रचातुर्याः अस्माकं गुरवः हरेकृष्ण शतपथी महोदयाः, संयोजकाः बुद्धेश्वर महोदयाः, आयोजकाः प्रशांत मोहला महोदयाः, मंगलकर्तारः सर्वे उपस्थिताः विद्वांसः भ्रातरः भगिन्यश्च। अत्र व्यासश्री परिवारे मम स्वागतम् इति हेतोः महान् आनन्दः मनसि आयाति। यतोहि व्यासश्री परिवारस्य विषये बहु किमपि जानामि, परन्तु कदाचित् अत्र नागतोऽस्मि। इदानीम् अस्माकं गोपालभ्रातृमहोदयैः अहं कथितः। अस्माकं गञ्जां मण्डलीयाः ये सन्ति तेषु विद्वत्सु कस्यचित् एकस्य विषये किञ्चित् वदतु। मया उक्तम् अवश्यं वदिष्यामि। तदानीं बुद्धेश्वर महोदयेन अहं सम्पर्कः कृतः। ते उक्तं जतिराज बसु महोदयस्य विषये तेषां लेखककृतिषु या यत्किमपि भवति गवेषणाधारा तद्विषये किमपि वक्तव्यमिति मया चिन्तितम्। अवश्यं वदिष्यामि। तदनन्तरं जतिराज बसु विषये मया किमपि ज्ञातम् आसीत्, पुनः बहु किमपि अनुसन्धानं कृतम्। मान्याः बसु प्रहराज नाम्ना असौ बसु उत्कल प्रान्तस्य इदानीम् उत्कल भवति तदानीम् अस्माकं गञ्जां मण्डल आसीत्। तत्र अनेके प्रान्ताः आसन्। येषु प्रान्तेषु खल्लिकोट् इति अष्टदुर्गस्य तत्र कश्चन राज्य आसीत्। तस्मिन् राज्ये असौ पुरुषोत्तमपुर निकटस्थ जगन्नाथपुर शासनग्रामे जन्म ग्रहणं कृतवान्। परन्तु अहं कथयामि, असौ न केवलं संस्कृतस्य साहित्यविषये एव धुरन्धरः आसीत्, अपितु बहुषु क्षेत्रेषु पारङ्गतः आसीत्। तद्विषये यथा कृतिषु अहं चर्चां विधास्यामि। अष्टादशशताब्द्याः प्रथमे भागे तत्र एतेषां जन्मविषये विरोधो अस्ति। कदाचित् पश्यन्तु, बाईकोळी महोदयः आचार्य बाईकोळी महोदयेन उक्तं 17 शताब्द्याः
प्रथमचरणे 1721 मध्ये अस्य जन्म आसीत् इति उक्तम्, परन्तु अन्यत्रापि अस्य जन्मविषये 1665 मध्ये अस्य जन्म आसीत् इति केषाञ्चित् मतमस्ति। भवतु यत्किमपि भवतु, अस्य जन्म भवति प्रायः सप्तदशशताब्द्याः प्राचीनभागे, अन्तिमशताब्दे अथवा अष्टादशशताब्द्याः प्रथमचरणे अस्य जन्म अभवत्। तदानीम् अष्टादशशताब्द्याम् अस्माकम् उत्कलप्रान्तस्य भौगोलिकस्थितिः भिन्ना आसीत्। अष्टादशशताब्द्याम् उत्कलस्य उत्तरभागे प्रायः मराठाशासनम् आसीत्, दक्षिणभागे अस्माकम् अंग्रेज जनानां शासनम् आसीत्। अतः उभयत्र उत्कलस्य भागद्वयम् अभवत्। तत्र मराठाशासने प्रायः मराठातः यत्र ये राजानः आसन् अथवा शासकाः आसन् तत्र मुसल्मान् अधिकारिणः आसन्, परन्तु अन्यत्र पक्षे तत्रापि मुसल्मान् अधिकारिणः आसन्, परन्तु तत्र अंग्रेज जनानाम् आधिपत्यम् आसीत्। अस्माकं गंजाम मण्डलः तदानीं माड्रास् प्रेसिडेन्सी मध्ये आसीत्। तस्मिन् समये तत्र दक्षिणभारतस्य प्रभावः अस्माकं गंजाम मण्डले अधिकः अभवत्। शिक्षाक्षेत्रे अपि अंग्रेजी शिक्षा भवतु वा संस्कृतशिक्षा भवतु, गंजाम मण्डलस्य स्थानं भवति तदा माड्रास् प्रेसिडेन्सीतः प्रभावितः अभवत्। एवं प्रकारेण अष्टादशशताब्द्याः आदिमचरणे अस्माकम् उत्तरभारतस्य ज्ञानपरम्परायाः प्रभावः अस्माकं गंजाम मण्डले अभवत्। अतः वसुप्रहराजादिषु ये च केचन विद्वांसः अभवन् तेषां समेषां कृतिषु वयं पश्यामः तत्सर्वं धारा ततः एव समजनि। यत्किमपि भवतु, अस्य विदुषः संस्कृतसाहित्यं प्रति महत् योगदानम् अस्ति एव। अस्य वंशपरम्परा यदि वयं पश्यामः तत् जगदानन्दपण्डा इति कश्चन विद्वान् आसीत्। सः देवान् रूपेण तत्र कार्यम् अकरोत्। तत्क्रमेण तस्य ज्येष्ठपुत्रः मुकुन्दपण्डा, तस्य च पुत्रः दिव्यसुन्दरमहापात्रः आसीत्। तत्र प्रथमः कनिष्ठश्च अस्ति रघुनाथसामन्तराय। एवं रघुनाथसामन्तराय इति एतस्य पुत्रद्वयं, ज्येष्ठः परमानन्दमहापात्रः, कनिष्ठः वसुप्रहराजः। वसुप्रहराजस्य अपि एकः पुत्रः तर्कपञ्चानन प्रहराजरूपेण प्रसिद्धः। एवं प्रकारेण येषां वंशपरम्परा अभवत्। तत्र अस्य अस्माकं गंजाम मण्डले गंजाम प्रान्ते यत्किमपि नामकरणं भवति तस्य साक्षात् कुण्डली आधारेण एव भवति। इदानीमपि तत्र ज्ञायते वसु इति कारणात् वकारात् वृषराशिरूपेण ज्ञायते। वृषराशि आदाय अस्य नाम अभवत्। बाल्यादेव वसु विचक्षणः आसीत्। ज्येष्ठभ्रातुः सकाशात् अयं प्रथमतः ज्ञानमर्जनं कृतवान्। अनन्तरं ग्रामस्य अवधानं प्रति गत्वा तस्य ज्ञानं विद्याध्ययनम् अभवत्। एवं प्रकारेण असौ ग्रामस्य अध्ययनं कृत्वा ग्रामस्य विद्यालये एव अध्ययनं विधाय पुनः अन्यत्र प्रायः गुरूणां समीपं गत्वा ज्ञानम् आदाय तत्र स्वकर्मणि स्वकार्यक्षेत्रे नियुक्तः अभवत्। असौ विचक्षणः आसीत् एव। अतः विचक्षणबुद्धिमन्तं दृष्ट्वा तदानीन्तन राजा नारायणदेवः आसीत्। सः तं देवान् रूपेण नियुक्तः। अष्टदुर्गराज्यस्य देवान् रूपेण असौ स्वपितुः यत् कर्म आसीत् स कर्मं सम्पादितवान्। एवं प्रकारेण
नीतिज्ञः असौ सर्वकर्माणि सुचारुतया सम्पादितवान्। दण्डनीतौ अपि राजनीतौ अपि अतीव विचक्षणः आसीत्। तस्य कार्येण सन्तुष्टः राजा तं प्रहराज उपाधि रूपेण तत्र प्रदत्तः। यदि सामन्तराय आसीत् वसुप्रहराज रूपेण तत्र नामकरणं जातम्। अयं वसुः स्वकीय जनपदे बहूनि कार्याणि सामाजिककार्याणि चकार। न केवलम् अयं राजनीतौ प्रसिद्धः अपि च तन्त्रसाधक आसीत्। महान् याज्ञिकः आसीत्। सोमयाज्ञी ज्योतिष्टोम यज्ञकर्मणि अयं प्रमुखः विचक्षणः आसीत्। एवं प्रकारेण असौ वसुः न केवलं साहित्यकर्मणि एव प्रसिद्धः अपि च सामाजिकक्षेत्रे अस्य योगदानम् अतीवम् आसीत्। तत्र समयः स्वल्पः, एतद्धिया तत्र कार्याणि न कथयामि। इदानीं साक्षात् एकम् अवश्यं वदिष्यामि। तत्र सामाजिकक्षेत्रे वसुमहोदयस्य तत्र परम्परा, तत्र कथा अस्ति, कथानिका अस्ति। अस्य वसुप्रहराजस्य कन्याद्वयम् आसीत्, तारा तारिणी नाम्ना। तत्र यदा कन्याद्वयम् 8 वर्षीय सम्भूतं तदानीं स्वतः बहिर्गतवत्यो, गृहं परित्यज्य गतवत्यो। अयं ज्ञातवान् यत् कन्याद्वयं कुत्र न येन अत्र न प्राप्तं, पुनः बहिर्गत्वा एकस्मिन् आपणे तत्र पृष्टवान्। आपणिकः कथितवान्, कन्याद्वयम् इतः मम बेङ्गल्स् नीत्वा इतः गतवन्तः, कथितवत्यौ यत् वसुदेवेन तत्र धनं प्रदास्यन्ति इति उक्त्वा तत्र उभौ अपि कुत्रचित् गतवत्यौ। एवं प्रकारेण तस्य तारा तारिणी नाम्ना मन्दिरमपि तत्र देव्याः मन्दिरम् अनेन संस्थापितं। पुनश्च कथा अस्ति, यदा यक्षस्य यज्ञे शिवस्य ताण्डवेन बक्षजदेशः अत्र पतितः, तदनुसारं तारातारिणीपीठः बक्षज संस्थापेन तारातारिणी नाम्ना प्रसिद्धमिति केषाञ्चित् विदुषां मतमस्ति। यद्वा भवतु, एवं प्रकारेण तारातारिणी नाम्ना तत्र प्रथमतः देवीस्थापनम् आसीत्। तदनन्तरं तारातारिणी नाम्ना मन्दिरं तत्र संस्थापितं, प्रसिद्धं च अस्ति। अस्य पुरुषोत्तमनगरस्य पाददेशे एव ऋषिकल्यायाः उपकण्ठे मन्दिरमिदं शोभते। अस्य मन्दिरस्य प्रतिष्ठाता, अस्य मन्दिरस्य निर्माता च अयं वसुप्रहराज एव। अपि च अन्यदेकम् अवश्यं वक्तव्यम् अस्ति। वसुप्रहराज गजपतिदिव्यसिंहदेवस्य द्वितीयस्य रक्षा अर्थमपि कार्यं सम्पादितवान्। मुसल्मान् जनानाम् आक्रमणेन यदा गजपति दिव्यसिंहदेवः तदानीम् अस्माकम् अष्टदुर्गराजानम् उक्तवान्, अयम् अत्र मुसल्मान् जनाः आक्रमकाः आगच्छन्ति, किं करणीयं, जगन्नाथस्य रक्षा अपि करणीया, कथं करणीयम् इति। तेन उक्तं, भवतु अस्माकम् अत्र पीठमस्ति, गुप्तपर्वतगह्वरम् अस्ति, मालप्रान्तः अस्ति, तन्मध्ये नियोजयिष्यामः इति। एतत् सर्वं कर्म वसुना एव विहितम्, अतः वसुमहोदयेन एव सर्वं कार्यं सम्पादितम् इति कथा विद्यते। अनेन तद्विषये अपि श्रीक्षेत्रमाहात्म्यम् अपि च धाम विषये सर्वं तत्र लिखितमस्ति। परन्तु श्रीक्षेत्रमाहात्म्यम् इति यद् लिखितं तद् इदानीं नोपलभ्यते। कदाचित् तालपत्ररूपेण प्राप्यते, तदापि कस्यचित् गृहे स्यात् इति मन्ये। यद्भवतु, अस्य वसुप्रहराजस्य न केवलम् एतदस्ति कर्म, अपि तु तन्त्रसाधकरूपेण बहु कर्म आसीत्।
पश्यन्तु भवन्तः, यदा अस्माकं बौद्धजनाः आगताः, बौद्धजनानाम् अशोकस्य धर्माशोकः यदा सम्मिलितः सम्भव अभवत्, तदानीं बौद्धजनाः अस्माकम् अस्मिन् क्षेत्रे स्वस्व तन्त्रसाधनायां निमग्नाः अभवन्। तत्र देवीपीठस्य पार्श्वे एव तारातारिणीपीठे अथवा बौद्धतान्त्रिकाः अस्माकं ऋषिकुल्यायाः उपकण्ठे साधनास्थलीरूपेण कार्यं सम्पादितवन्तः। अतः नद्याः अववाहिकायां, पर्वतस्य शिखरदेशे, पर्वतस्य गुहायां वा बौद्धतान्त्रिकाः साधनरताः अभवन्। अतः तत्तत् क्षेत्रेषु इदानीं तन्त्रसाधनस्य स्थलीरपि भवति। असौ तन्त्रसाधनायां तत्र कृतभूरि परिश्रमः वसुः चमत्कृतकार्याणि अपि सम्पादितानि सन्ति। यज्ञकर्मणि, अग्निष्टोमयज्ञकर्म सम्पादने तत्र तन्त्रसाधनायाः प्रभावः तेन प्रदर्शितः। यत् वा भवतु, एवं प्रकारेण असौ सामाजिककर्मणि बहुकिमपि कार्यं सम्पादितवान्। वसुप्रहराजस्य इदानीं सारस्वतसाधनाविषये किञ्चित् उच्यते। सारस्वतसाधकः वसु संस्कृतसाहित्ये अस्माकम् उत्कलीय विद्वत् परिषदि च महत् स्थानं स्थापयति। अस्य काव्यं श्लेषकाव्यं राघवजादवीय महाकाव्यं। तदनन्तरं न केवलम् असौ कविरेव अस्ति, महान् वैयाकरणः। वसुप्रक्रिया अथवा सामान्यप्रक्रिया नाम्ना कश्चन प्रक्रियाग्रन्थः अनेन विरचितः। कविभाष्यटीका अपि अनेन विरचिता। तत्र परशुरामसंवाद इति कश्चन काव्यग्रन्थः, अपि च व्याकरणशिक्षा इति नाम्ना कश्चन लघु व्याकरणग्रन्थः अपि बालानां कृते अयं विरचितः। अपि च राधाकृष्णपञ्चामृत इति राधाकृष्ण तत्र भक्तिकाव्यमपि तत्र लिखितं। ऋषिकुल्यायाः प्रशस्तिकाव्यमपि अनेन लिखितमस्ति। योगसंहारः, तन्त्रसाधनायां योगसंहारः अपि तत्र सम्यक्तया लिखितमस्ति। सपिण्डीकरणं कथं सपिण्डीकरणं भवति, सपिण्डीकरणविषये तत्र लिखितमस्ति। शरणश्रीक्षेत्रम् इति श्रीक्षेत्रस्य महान् महत्त्वमपि अनेन सम्यक्तया लिखितमस्ति। न केवलम् एतत्, अपि च मया तत्र आर्कैव् मध्ये गत्वा दृष्टम्। एतदेव मया ज्ञातमासीत्, परन्तु यदा आर्कैव् मध्ये गतं तत्र अस्य विषये महान् तत्र लिखितम् अस्ति। अस्माकं ख्यातनामा पण्डितः, अष्टदुर्गस्य प्राचीनः ज्योतिर्विदः पण्डित बायिकुळि महोदयस्य मतानुसारं तत्र लिखितमस्ति अष्टगडदुर्गस्य परम्पराविषये। तत्र लिखितमस्ति असौ खरिडा वीर जगन्नाथपुर शासने जन्मग्रहणम् अकरोत्। अस्य अग्निष्टोम यज्ञस्य प्रभावः प्रायः उत्कलप्रान्ते समभवत्। अयं बहुभिः उपाधिभिः सम्मानितः। वसुप्रक्रिया सामान्यप्रक्रिया नाम्ना व्याकरणग्रन्थः अनेन विरचितः। राघव यादवीय काव्यस्य प्रणेता। अपि च मुक्तिनाटिका अपि अनेन विरचिता। सर्वोपरि महाभाष्यस्य उपरि एका टीका अपि अनेन विरचिता इति तेन विलिखितम्। एतत् मया यद् दृष्टं, मया चिन्तितम्, अवश्यं महाभाष्य उपरि यः टीकां लिखति सः न केवलं साधारण विद्वान् अपि तु महान् विद्वान् अवश्यं भविष्यति। यद्वा भवतु, एवं प्रकारेण अस्य साहित्यसंहारः विद्यते। साहित्यसंहारेषु इदानीम् अस्माभिः ज्ञातम् अस्य विचित्र
प्रतिभा दरीदृश्यते। न केवलं व्याकरणशास्त्रे अपि तु साहित्यशास्त्रे अपि च योगशास्त्रे तंत्रशास्त्रे राजनीतौ अर्थशास्त्रे च महान् ज्ञानं या महत् ज्ञानम् आसीत् इति अनुभूयते। अस्य कृतिषु प्रथमतः क्रमेण वयम् आलोचयिष्यामः। प्रथमतः वयम् आलोचयिष्यामः काव्यक्षेत्रं। यतोहि अस्य काव्यम् अस्ति प्रशस्तिकाव्यं, भक्तिकाव्यम् अपि च महाकाव्यं। काव्येषु प्रशस्तिकाव्यम् अस्ति ऋषिकुल्या प्रशस्ति। मया ज्ञायते प्रशस्तिकाव्यं ऋषिकुल्या प्रशस्ति पंडितराज जगन्नाथस्य प्रभावेण प्रायः भवेत् इति मन्ये। प्रशस्तिकाव्यस्य ऋषिकुल्यायाः ज्ञानं भवति। अपि च असौ कृष्णभक्तः आसीत्। अतः कृष्णभक्तित्वेन यत्र कुत्रापि पश्यामः हरेः प्रभावात् विरचितः, हरेः प्रभावात् प्राप्तः इति लिखितं। स हरिः भगवान् श्रीकृष्ण एव। अतः श्रीकृष्णस्य राधाकृष्णस्य एव विषये अयं पञ्चामृतं नाम्ना काव्यग्रन्थः विरचितः। मुख्यतया अनेन राघवजादवीयम् इति महाकाव्यं विरचितं। तत्र राघवजादवीयविषये किञ्चित् वक्तव्यमेव। अस्माकम् उत्कलप्रान्तस्य महान्तः विद्वांसः यथा कविडिण्डिम प्रभृतयः आचार्याः आसन्, तेषां बहु किमपि ज्ञानम् आसीत्। कविडिण्डिम जीवदेवाचार्यः अकबर सम्राट् समये आसीत्। तदनन्तरमपि कविराजसूरी इति महान् विद्वान् आसीत्। तेन राघवपाण्डवीय महाकाव्यं विरचितं। 13 सर्गात्मकं राघवपाण्डवीय महाकाव्यं 13 सर्गेषु सम्यक्तया राघवस्य, रामचन्द्रस्य, पाण्डवनाम युधिष्ठिरस्य या पञ्चभ्रातॄणां युधिष्ठिरस्य च यत्किमपि अयनम् आसीत् या मार्गः आसीत् तद्विषये तत्र सम्यक्तया विरचितः अस्ति। परन्तु तम् आधारीकृत्य अनेन राघवयादवीयम् इति लिखितं। तत्र मया यद् दृष्टमस्ति, प्रथमतः राघवपाण्डवीयग्रन्थे लिखितमस्ति तस्यावदात्तै कविसूरी सूक्तै संस्तूत नाना गुणरत्न राशेः विनोद हेतुः कविराजसूरीर निबंधन द्वंद्वमिदं विधत्ते। निबंधन द्वंद्वं विधत्ते इति लिखितं। द्वंद्वकाव्यं, श्लेषकाव्यम्। एकस्य श्लोकस्य अर्थद्वयं भवति। तत्तु मया यदा म्यूजियं मध्ये दृष्टं तस्य प्रतिद्वयम् अस्ति। राघवपाण्डवीयं तत्र कृतिद्वयम् अस्ति, परन्तु पाण्डुलिपिद्वयं विद्यते राघवपाण्डवीयस्य। एकस्य पाण्डुलिपि इत्यस्य अर्धमस्ति, अपरं सम्पूर्णमस्ति। तस्य हृदयाळु रसावह नाम्ना टीका विद्याकरपुरोहितेन विरचितमस्ति। तत् सम्यक्तया विरचितं। यदि कश्चन चिन्तयति तस्य समीक्षात्मक अध्ययनमपि अथवा क्रिटिकल एनालिसिस् अपि कर्तुं शक्नोति। तो क्रिटिकल एनालिसिस् अति समीचीनं भविष्यति। यद्वा भवतु, तम् आधारीकृत्य अनेन तत् लिखितं राघवयादवीयकाव्ये साक्षात् हरेः प्रसादने धर्मात्मजाधीश्वरयोः अनन्तभूत श्रिया चारुतरा कृतिर्नः एकीकृताश्लेष विशेष लोभात् एषा तनुश्चेतसि भावनीया इति
प्रथमश्लोकः प्रारम्भे तत्र लिखितं तमेव उक्तं धरात्मजा अधीश्वरयोः अनन्तभूतिश्रिया। धरात्मजाधीश्वर इति कथनेन धरायाः आत्मजा पुत्रः आत्मजः तस्य अधीश्वरः स्वामित्वेन रामः कृष्णश्च अनयोः अनन्तभूतिश्रिया चारुतरा श्रिया एकीकृता मया यत्किमपि कृतिरूपेण चारुतरा वर्तते तत्र केवलं शेषविशेषलोभात् एषा तनु चेतसि भावनीया। शेषविशेषलोभात् मम लोभः जातः तत् अनयोः श्लेषक्लाव्यात्मकं काव्यं विलिखितव्यम् इति धिया तत्र मया लिखितम् इति प्रथमतः प्रतिज्ञां विधत्ते। एवं प्रकारेण अत्र प्रथमे एव अत्र श्लोकः अस्ति, अहं केवलं नाममात्रेण कथयामि। प्रथमश्लोके सः लिखति, पश्यन्तु राघवयादवीयमपि एतत् एकं वक्तव्यमासीत्। राघवयादवीयम् इति एकं काव्यं 50 श्लोकात्मकमपि अस्माकं वाट्सप् मध्ये भ्रमति, ग्रुप् मध्ये भ्रमति। तत्र लिखितमस्ति यत्किमपि राघवयादवीयं तत्र अक्षरक्रमेण वामतः दक्षिणं प्रति पठामः तर्हि रामस्य स्वरूपम्, अपि च दक्षिणतः वामं प्रति यदि वयं पठामः तत्र कृष्णस्य स्वरूपं या अर्थं कृष्णस्य विषये ज्ञातुं शक्नुमः। परन्तु अत्र तथा नास्ति। अत्र 13 सर्गात्मकः महाकाव्यः 13 सर्गात्मकं महाकाव्यं विद्यते। अस्मिन् काव्ये प्रत्येकं श्लोके पश्यन्तु, न केवलं तत्र प्रत्येके श्लोके श्लेषाः भूरितया विद्यन्ते। अतः अस्मिन् श्लेषकाव्य परम्परायाम् अस्य श्रेष्ठकाव्यरूपेण भवितुम् अर्हति इति मदीयमति। यावत् भवतु तत्र प्रथमः श्लोकः लिखति, यः पूतना मारण लब्धवर्ण काकोदरो येन विनील दर्पः यशोदयालङ्कृतमूर्तिरव्यात् नाथो रघूनाम् अथवा यदूनाम् इति आरम्भं करोति, मङ्गलाचरणं विदधाति। तत्र राघवपक्षे पूतना मारण लब्धवर्ण इति कश्चन पदमस्ति। पूतना मारण लब्धवर्णस्य श्लेषः भवति पूतनामा रणलब्धवर्णः इति रामपक्षे। पूतनामा पवित्रनाम, रणलब्धवर्णः नाम रणे लब्धख्यातिः असौ रामः। परन्तु यादवपक्षे नाम कृष्णपक्षे पूतना मारण लब्धख्याति। पूतना या राक्षसी आसीत् तस्याः मारणे लब्धकीर्तिकः अयम्। अनन्तरं काकोदरस्य अपि श्लेषो भवति। पश्यन्तु, काकस्य उदं राति इति उदरः, या काकस्य जयन्तकाकस्य विनाष्टकर्तुः अयं रामः। परन्तु काकस्य कालीयसर्पस्य दर्पभञ्जकः असौ कृष्णः। काकोदरन कथनेन उभयोः श्लेषः येन विनीलदर्पः यशोदयालङ्कृतमूर्तिः, तत्रापि श्लेषो अस्ति। तत्र रामपक्षे यशः दया च उभाभ्याम् अलङ्कृतः कृतिः रामः, यशोवान् दयावान् च। परन्तु यादवपक्षे यशोदया अलङ्कृतः, यशोदया असौ अलङ्कृतः अस्ति। वस्तुतः यशोदास्य माता भवति, परन्तु अलङ्कृतमाता। एवं भूतं ध्वनिः तत्र ध्वन्यते। भवतु एवं नाथ रघूणां वा यदूनां नाथ रघूणां नाथ वा अभ्यात्। एवं प्रकारेण प्रत्येकस्मिन् अवं पश्यन्तु, सर्वत्र श्लोकेषु महान् श्लेष अलङ्कारस्य प्रभावः दरीदृश्यते। अपि च अन्ते तत् सर्वत्र अस्य राघव यादवीय ग्रन्थे या काव्ये 13 सर्गेषु सर्वत्र सर्गस्य नाम अपि प्रदत्तः अन्तिमे। अपि च किं लिखितं, हरेः प्रसादाय विधीयमाने काव्ये शुभे राघव यादवीये जगाम रामान्वय राजधानीं सकीर्तनाख्य प्रथमोत्तर सर्गः। प्रथम सर्गस्य नाम कीर्तन आख्यः प्रदत्तः। कीर्तनं
भवति संकीर्तनं तत्र प्रथम रामान्वय राजधानी इति अत्र भवति श्लेषः राम नाम रमणीय अन्वयन वंश यत्र तस्मिन् राजधान्यां सः रामः कृष्णश्च उभौ गतं मथुरायामपि अथवा अत्र अयोध्यायामपि उभयत्र न श्रूयते किमपि। हरि ओम्। हाँ राघवपाण्डव्यकाव्ये श्रूयते वा? राघवपाण्डव्यकाव्ये यथा आसीत् तथैव अत्रापि राघव यादव्यकाव्ये अपि प्रत्येकस्मिन् सर्गे तत्र सर्गस्य नामकरणम् अनेन विहितमस्ति। नाम पवित्र दशमत्र सर्गः दशमसर्गस्य नाम पवित्र इति उक्तम्। एवं प्रकारेण सर्वत्र अस्माभिः केवलं सूचना मात्रम् अत्र प्रदीयते। अन्ते च अनेन प्रदत्तम् अन्ते लिखितमस्ति कथमस्य नामकरणं तत्र लिखितमस्ति मनोहरैरेव गुणैरुपेतं शुभोदयं राघव यादवीयं काव्यं तदेतत् वसुदेव नाम्ना कृतं रसज्ञाः परिशीलयन्तु। रसज्ञाः एतत् काव्यं परिशीलयन्तु परिशीलयन्तु इति कथनेनापि ध्वनिर्भवति। यत्किमपि तत्र अधिकमस्ति चेत् प्रशंसन्तु, अपि च त्रुटिरस्ति चेत् कथयन्तु, समालोचयन्तु। एवं प्रकारेण परिशीलयन्तु शब्दः अत्र मया दृष्टं। तत्र दृष्ट्वा मया चिन्तितं वस्तुतः परिशीलनाय सर्वेषां कृते कथयति। यदि कश्चन विद्वान् एव तत् कथयितुं शक्नोति, यथा अस्माकं यदुमणि महोदयः यदुमणि आसीत् तत्र उत्कलप्रान्ते सर्वथा श्लेषरूपेण एव तत्र कथयति। तत्रापि परिशीलनशब्दः तेन बहु प्रकारेण प्रयुक्तः। यद्वा भवतु एवं प्रकारेण राघवयादवीय ग्रन्थ यत् काव्यमासीत् काव्यस्योपरि अस्माकं हरिकृष्ण शतपथी महोदयैः एव प्रथमतया काव्यस्य समालोचना तत्र समालोचनात्मकम् अध्ययनम् इति नाम्ना शोधोपाधिः प्राप्तः। अस्य काव्यस्य विषयः आसीत्, परन्तु तेषां यः ग्रन्थः अस्ति तस्मिन् समये तेन सम्यक्तया लिखितमस्ति, समालोचनात्मकम् अध्ययनं तत्र कृतं विहितमस्ति। मया तत् सः ग्रन्थः न दृष्टः, परन्तु यदा गतदिने गतवान् तत्र सदाशिवपरिसरं प्रति तत्र अवकाशः आसीत्, अतः सः ग्रन्थः न दृष्टः। परन्तु मम कश्चन छात्रः सः उक्तवान्, सर् तत्र संक्षेपेण तेन लिखितमस्ति, तदुपरि बहु कर्म करणीयम् इति अनुभूयते। भवतु वा एवं प्रकारेण काव्यस्य समीक्षात्मकम् अध्ययनं जातमस्ति, परन्तु उभयोः तुलनात्मकम् अध्ययनमपि आवश्यकम्। क्रोनोलॉजिकली सर्वे काव्यपरम्परा क्रोनोलॉजिकल क्रमानुसारं समीक्षात्मकम् अध्ययनानां तुलनात्मकम् अध्ययनमपि अनन्तरं व्याकरणस्य प्रभावः मम उपरि अधिकः पतितः। यतोहि अहं वैयाकरणः, तत्र अस्माकम् उत्कलप्रान्ते वैयाकरणानां तत्र सारस्वतवैयाकरणाः पाणिनीयवैयाकरणाः एवं प्रकारेण भिन्नाः दृश्यन्ते। तदानीं समये उत्कले सारस्वतव्याकरणस्य प्रभावः अधिकः आसीत्, दक्षिणप्रान्ते पाणिनीयव्याकरणस्य प्रभावः अधिकः दृश्यते स्म। परन्तु पश्यन्तु, अस्माकं बालेश्वर इत्यादिक बालेश्वर यद् मण्डलम् इदानीं वर्तते तदानीन्तनसमये कलिकता नाम बङ्गप्रदेशस्य प्रभावः अधिकः तत्र आसीत्। बङ्गीयाः जनाः सारस्वतव्याकरणे सिद्धाः अभवन् आसन्। तदानीं तस्य प्रभावः अस्माकं
कर, लोकेश कर इत्यादि विद्वांसः आसन्। ये सारस्वत व्याकरण महान् धुरन्धरः अभवन्। परन्तु दक्षिणप्रान्ते अस्माकं पाणिनीय व्याकरण परंपरा प्रसिद्धा आसीत्। अष्टाध्यायी काशिका महाभाष्यस्य प्रभावः अधिकः अभवत्। तथैव वसुप्रहराजः अस्माकं यत्र उत्कलीय प्रान्तस्य गञ्जां भवतु वा अष्टदुर्ग भवतु, तत् सर्वं गञ्जां मण्डले एव आसीत्। गञ्जां मण्डले सर्वत्र संस्कृतस्य पाठशालासु व्याकरण पाणिनि व्याकरणस्य प्रभावः अधिकः अभवत्। यदा तत्र लिखति मया अष्टाध्यायी काशिका इत्यादिकम् अधीत्य भाष्यमपि अधीतवान्, तत् अनेन ज्ञायते भाष्य अध्ययनं बहु कठिनं भवति। भाष्य अध्ययनं यः करोति सामान्यः वैयाकरणः न भवति। अनेन तत्सर्वम् अधीत्य अपि च मया ज्ञायते गोदावरी प्रान्ते अस्माकं गञ्जां मण्डलस्य च प्रभावः गोदावरी उपान्तपर्यन्तं भवति स्म। ऋषिकल्यातः गोदावरी पर्यन्तं प्रायः शताधिकाः संस्कृतपाठशालाः अभवन्। तत्र संस्कृतपाठशालासु व्याकरणस्य प्रभावः साहित्यस्य तु भवति एव सर्वत्र, परन्तु पाणिनिव्याकरणस्य प्रभावः तत्र अधिकमासीत्। यदा अस्माकं सदाशिवपरिसरे प्रथमतः पूर्वं या उत्कले अस्माकं सारस्वतव्याकरणस्य प्रचलनम् अभवत्। रामाज्ञं पाण्डेय महोदयेन पाणिनिव्याकरणस्य प्रचलनं कृतं। तदनु अस्माकम् अत्र पाणिनिव्याकरणस्य प्रचलनं भवति स्म। परन्तु ततः पूर्वम् 18 शताब्दीषु च 17 शताब्दीषु प्रभृतिषु अस्माकं गञ्जां मण्डले पाणिनिव्याकरणस्य प्रभावः अधिकः आसीत्। तत्रापि न केवलं व्याकरणम् अपि तु धर्मशास्त्रस्य धुरिणः तत्र आसन्। एवं प्रकारेण अस्माकं ये गुरवः प्राचीनः विद्वांसः तेषां व्याकरणस्य प्रभावः अस्य जतिराजमहोदयस्य उपरि समजनीयः पतितः। तत्र जतिराजमहोदयः व्याकरणस्य प्रथमे फणिभाष्यं लिखितम् इति अनुमीयते। तत्र ग्रन्थः इदानीं नोपलभ्यते, परन्तु तेषां कश्चन व्याकरणग्रन्थः सामान्यप्रक्रिया उपलभ्यते एव। सामान्यप्रक्रिया ग्रन्थेषु नाम बहु मूल्यवान् ग्रन्थः वर्तते। तत्र प्रथमतः सः लिखति नारायणं नमस्कृत्य करुणावरुणालयं क्रियते बालबोधाय सामान्य प्रक्रिया मया। ततः पूर्वं स लिखति श्री गणेशाय नमः अभिघ्नमस्तु। अनन्तरम् अथ शब्दानुशासनम् इति ज्ञायते। यदि केचन वदन्ति वसुप्रक्रिया या अस्ति सा प्रक्रिया भट्टोजीदीक्षितस्य अनुसारं लिखितम् इति, परन्तु अहं कथयामि भट्टोजीदीक्षितः महान् विद्वांसः महामहोपाध्यायः सत्यं, परन्तु तस्य प्रभावः कदाचित् स्यात्, परन्तु अयं ग्रन्थः स्वतन्त्रः। अत्र स्वतन्त्रता तत्र किञ्चित् भिन्नता विद्यते। यत्र प्रथमतः अथ शब्दानुशासनमिति विलिख्य पुनः सूत्राणां 14 माहेश्वरसूत्राणां वर्णनं कृतम्। अनन्तरम् अत्र लिखितमस्ति तत्र भट्टोजीदीक्षितेन लिखितम् अन्ते इति माहेश्वराणि सूत्राणि, अनेन तथा न लिखितम् इति प्रत्याहारसूत्राणि, प्रत्याहारविधायकानि एव सूत्राणि इति सिद्धान्ततया अनेन प्रतिपादितम्। तथैव वसुमहाराज सूत्राणि वर्तन्ते, सूत्रेषु एव क्रम भिन्नता वर्तते। अतः क्रमेषु अपि सिद्धान्तकौमुदी क्रमः अत्र तथा न उपलभ्यते। सिद्धान्तकौमुद्यां क्रमः भिन्नः, अत्रापि क्रमः भिन्नता विद्यते। अत्र यत्र यथा अष्टाध्यायी क्रमेषु अस्माकं सूत्राणाम् अर्थाः भवन्ति, अनुवादादिकं भवितुमर्हति, अथवा
पूर्वसूत्राणि सूत्रेषु तत्र पदानि यदि अस्माभिः अनुवर्तनं करिष्यन्ते तदानीं या अनुवर्तनं क्रियन्ते तथैव पूर्वसूत्र तदनन्तरं तत्सूत्रमेव भवति तदनुसृत्य अनेन लिखितमस्ति। तत्र बहु कर्म अत्र करणीयमस्ति। मम अधीने एकः छात्रः शोधछात्रः शोधकर्म कृतवान्। तत्र सामान्यप्रक्रियायाः समीक्षात्मकम् अध्ययनं केवलं तत्र हलन्त पञ्च केवलं नामप्रकरणपर्यन्तं नाम अजन्त हलन्तभागपर्यन्तमेव मया सम्पादितम्। अपि च सः सम्यक्तया लिखितवान्। अस्य प्रायः सम्पूर्णं नोपलभ्यते। सामान्यप्रक्रियायाः केवलं प्रथमभागः उत्तरभागः अपि च समासभागः इदानीम् उपलभ्यते। तत्र क्रमेषु यथा अस्माभिः दृश्यते सिद्धान्तकौमुद्यां कारक स्त्री प्रत्यय इत्यादिकं पूर्वमेव लिखितमस्ति अजन्त हलन्तानन्तरं, परन्तु अनेन तथा न लिखितं। प्रक्रिया इति कथनेन प्रथमतः शब्दप्रक्रिया, अनन्तरं धातुप्रक्रिया, अनन्तरं समासप्रक्रिया, अनन्तरं कृदन्तप्रक्रिया, एवं प्रकारेण प्रक्रियाणां समाधानं कृत्वा पुनः कारक स्त्री प्रत्यय इत्यादिकानां संयोजनं कृतमस्ति। तत्र भेदः भिन्नः विद्यते। एवं प्रकारेण सामान्यप्रक्रियाग्रन्थोऽपि वैयाकरणग्रन्थः तत्र सम्यक्तया अनेन सामान्यतया यथा लिखितं महाभाष्यस्य सिद्धान्तमेव साक्षात् आनीय अत्र उपस्थापितवान्। महाभाष्यस्य यः सिद्धान्तः यथा हलन्त्यमिति सूत्रद्वयम् अनावश्यकं, केवलम् एकेन सूत्रेण समाध्यते अनेन। तत्र हलञ्च हल्च हल्च इति महाभाष्यसिद्धान्तमानीय अत्र सम्पादितम्। अनन्याश्रयदोष इत्यादिकं यत्किमपि अस्ति तत् खण्डयितुं शक्यते। एवं प्रकारेण सामान्यतया बालानां सुखबोधाय इति लिखति। यदि बालानां कृते अयं ग्रन्थः लिखितः, परन्तु यथा यः सिद्धान्तपक्षः आवश्यकः सः अत्र सम्पादितः तत्र लिखितः वर्तते। एवं प्रकारेण सामान्यप्रक्रियाग्रन्थः विद्यार्थिनां कृते महान् समालोचनापरकः ग्रन्थः वर्तते। तत्र समासप्रक्रियायाः अपि च धातु सन्नन्तादि यत्किमपि भवति तिङन्तानां कारक स्त्री प्रत्यय इति अनयोः भागः मया न प्राप्तः, सर्वत्र अन्वेषितः परन्तु न प्राप्तः। अतः कदाचित् एतेषामपि अन्वेषणमपि अस्माकं कार्यं भवति, अनुसन्धानस्यपि कार्यं भविष्यति, तद्विषये अपि कार्यं करणीयं भविष्यति। व्याकरणे अस्माकं प्रक्रियाग्रन्थेषु इदानीं ग्रन्थलेखनं न दृश्यते, परन्तु अधुनातनयुगे अस्माकं कश्चन माता अस्ति, सा सम्यक्तया लिखति इति श्रूयते। तत्र भागद्वयम् आगतमिति, परन्तु सामान्यप्रक्रियाग्रन्थः सम्यक्तया उद्घाट्य तस्य समालोचनात्मकं तस्य क्रिटिकल एनालिसिस् अपि कर्तुं शक्यते, तद् आवश्यकं भविष्यति। छात्राः एतेषां यतिमहोदयानां तान्त्रिकसाधना विषये अपि कार्यं कर्तुं शक्नुवन्ति। योगसाधना विषये यः ग्रन्थः विद्यते तदुपरि कार्यं कर्तुं शक्नुवन्ति। एवं प्रकारेण यतिमहोदयानां महान् यः परिश्रमः तदा सार्थकः भविष्यति, यदा वयं तत्सर्वम् उद्घाट्य समाजस्य अग्रे संस्थापयिष्यामः। एवं प्रकारेण अस्माभिः यत्किमपि पठितं, यत्किमपि अनुसन्धानं विहितं तत् अत्र कथितम्। अग्रे च एतेषां बहु अधिकम् अन्वेषणम् आवश्यकम् अस्ति। तत् करणेन अस्माकं संस्कृतस्य क्षेत्रे अधिकं लाभाय भविष्यति इति उक्त्वा विरम्यते। जयतु भारतं, जयतु संस्कृतं। नमो नमः। धन्यवादाः आचार्याः। अद्य भवन्तः जतिराजबसुमहोदयानां कृतिषु गवेषणाधारा इति विषयम् आधारीकृत्य सम्यक् आलोचितवन्तः। तत्र बसु
महा वसुम प्रहराजः तत्र खलिकोट इति अष्टदुर्गे पुरुषोत्तमनगरे जगन्नाथपुरे इति ग्रामे जन्मग्रहणं कृतवान् इति भवान् उक्तवान्। अस्य जन्म समय विषये तत्र ऐतिहासिकानां मतपार्थक्यं वर्तते। तत्र केचन कथयन्ति 1665 मध्ये तस्य जन्म, पुनश्च केचन कथयन्ति 1720 इति मध्ये तस्य जन्म। यद्वा भवतु, वयं तत्र 17 शताब्द्याः अन्तिमे भागे अथवा 18 शताब्द्याः प्रथमभागे तस्य जन्म अस्मिन् एतदेव वयं वक्तुं पारयामः। ते स्वाधीनतायाः प्राक् उत्कलस्य का स्थितिः आसीत् अस्मिन् विषये अपि भवन्तः उक्तवन्तः। माड्रास् प्रेसिडेन्सी मध्ये कथम् अस्माकं गञ्जां मण्डलः आगच्छति स्म, अस्मिन् विषये भवान् सम्यक् उक्तवान्। तत्र वंशपरम्परा विषये भवन्तः सम्यक् आलोचितवन्तः। तत्र जगदानन्दपण्डा कश्चन देवान् आसीत्, तस्य पुत्रः मुकुन्दपण्डा, दिव्यसुन्दरपण्डा तस्य पुत्रः, पुनश्च रघुनाथ सामन्तः आसीत्, तस्य कनिष्ठपुत्रः अस्माकं वसुप्रहराज महोदयाः आसन्। तत्र ज्येष्ठभ्रातुः सकाशात् ते ज्ञानार्जनं कृतवन्तः। राजा नारायणदेव अष्टदुर्गस्य तत्र देवानुरूपेण वसुप्रहराजं नियुक्तवान्। तत्र प्रहराज इति भवति तस्य उपाधि, नारायणदेवेन अयम् उपाधि प्रदत्तः। पुनश्च ते न केवलं तन्त्रसाहित्ये ते तन्त्रसाधकाः आसन्, सोमजाजी अपि आसन्, तस्य कन्याद्वयम् आसीत्। भवन्तः यथा उक्तवन्तः, एकस्याः नाम तारा, अपरस्याः नाम तारिणी आसीत्। तत् मने तौ कथं गृहं त्यक्तवत्यौ अस्मिन् विषये अपि भवन्तः सम्यक् उपस्थापितवन्तः। तारातारिणी पीठस्य नामकरणं मन्ये तयोः नाम अनुकृत्य अभवत् इति भवन्तः उक्तवन्तः। तत्र गजपति दिव्यसिंहदेवस्य रक्षार्थम् इमे कार्यमपि कृतवन्तः। पुनश्च तत्र सारस्वत साधना, एतेषां सारस्वत साधना विषये भवन्तः सम्यक् आलोचितवन्तः। तत्र राघवजादवीयं महाकाव्यं यत्तु संस्कृतसाहित्ये अस्माकं वर्तते द्विसन्धानकाव्यम्, अर्थात् एकस्मात् श्लोकात् यत्र अर्थद्वयं बोधः भवति तत् काव्यम् उच्यते द्विसन्धानकाव्यं वा श्लेषकाव्यम् इति उच्यते। तत्र राघवजादवीयं भवति तत्र द्विसन्धानकाव्येषु अन्तर्गतं वर्तते। तत्र एकस्मिन् पक्षे राघवानाम् अपरस्मिन् पक्षे जादवानाम् अर्थबोधः भवति इति भवन्तः उक्तवन्तः। तेषाम् अस्माकं कवि वसुप्रहराज महोदयानां कृतिषु कवि भाष्यटीका अपि वर्तते, परशुरामशिक्षा, राधाकृष्ण पंचामृतं, व्याकरणशास्त्रं। न केवलं ते साहित्यशास्त्रे, व्याकरणशास्त्रे अपि महाभाष्यस्य उपरि ते टीकामपि रचितवन्तः। तत्र व्याकरणशास्त्रे सामान्यप्रक्रिया अर्थात् प्रक्रियाविषयम् आधारीकृत्य ते ग्रन्थं रचितवन्तः। तेषु ग्रन्थेषु सामान्यप्रक्रिया इति कश्चन ग्रन्थः अस्ति। पुनश्च सपिण्डीकरणं, शरण श्रीक्षेत्रम्, एवं प्रकारेण तेषां कृतयः सन्ति। पुनश्च मुक्तिनाटिका अपि काचित् टीका वा काचित् नाटिका ग्रन्थः वर्तते। तत्र ऋषिकुल्या प्रशस्ति अपि तेषां महान् ग्रन्थः अस्ति। पंडितराज जगन्नाथस्य प्रभावः अत्र काव्ये दृश्यते, भवन्तः उक्तवन्तः। तत्र सारस्वत व्याकरणस्य अपि च पाणिनीय व्याकरणस्य कथम् अस्माकं उत्कलप्रदेशे वा अस्माकं प्रतिवेशी राज्ये पश्चिमबङ्गे कथं प्रभावः आसीत् अस्मिन् विषये भवन्तः सम्यक् उक्तवन्तः। तत्र सारस्वत व्याकरणस्य उत्तरप्रान्ते, उत्कलप्रदेशस्य उत्तरप्रान्ते प्रभावः आसीत्, दक्षिणप्रान्ते प्रभावः आसीत् पाणिनीय व्याकरणस्य। एवं अत्र अस्माकं कवीनां कथं महान् योगदानः वर्तते अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। पुनश्च जादव माधवीयं
पुस्तकात् तत्र भवन्तः श्लोकान् उद्धृत्य तस्य कथम अर्थ भवति एकस्मिन् पक्षे यादवानां कृते पाण्डवानां कृते अस्मिन् विषये सम्यक् रूपेण आलोचितवन्तः इति हेतोः अत्र छात्राः अस्माकं ये गवेषकाः सन्ति ते अस्मिन् विषये गवेषणां कर्तुं पारयिष्यन्ति। अर्थात् तत्र 13 सर्गात्मकं राघवयादवीयम् इति काव्ये तत्र अलङ्कारचर्चा वा तत्र अर्थ विषये ते अपि माने कथम् एकस्मात् श्लोकात् तत्र श्लेषालङ्कारः भवति अर्थद्वयं निर्गच्छति अस्मिन् विषये छात्राः गवेषणं कर्तुं प्रभवेयुः। अस्तु, भवन्तः सम्यक् रूपेण अत्र बसुप्रहराज महोदयानां काव्यकृतिषु गवेषणाधारा कथं भविष्यति, अस्माकं छात्राः कथं गवेषणं कर्तुं प्रभवेयुः, अस्य कवेः या कृतयः सन्ति तासां कृतीनां पाण्डुलिपयः कुत्र इदानीम् उपलभ्यन्ते अस्मिन् विषये अपि भवन्तः सम्यक् उक्तवन्तः इति हेतोः मन्ये अस्माकं छात्राणां महान् उपकारः भविष्यति। यदि केचन छात्राः अस्मिन् विषये वा प्रहराज बसु महोदयानां कृतिषु आलोचनं वा गवेषणं कर्तुम् इच्छन्ति ते तत्र गत्वा तत्र अनुसन्धानं गवेषणं वा कर्तुं पारयिष्यन्ति इति हेतोः व्यासश्री परिवारपक्षतः भवतां कृते साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अस्माभिः सह ये इदानीं संयोजिताः सन्ति रायगंज विश्वविद्यालयस्य संस्कृतविभागस्य विभागीयमुख्याः अतनुआढ्यमहोदयाः तेषां कृते धन्यवादार्पणं करोमि। पुनश्च अत्र अस्माभिः सह संयोजिताः सन्ति प्रसिद्धाः साहित्यिकाः अलङ्कारिकाः तत्र पुरीस्थे सदाशिवकेन्द्रपरिसरस्य डॉक्टर सुशांत कुमार राजमहोदयाः इमे अपि गतदिवसे अस्माकं कार्यक्रमे आलोचितवन्तः नूतनं विषयम् आधारीकृत्य ते अपि आलोचितवन्तः छात्राणां ज्ञानवर्धनाय हेतुः अभवत् इति हेतुः तेषामपि अस्माकं परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अस्माकं सुनेली देई महोदयाः सदैव अस्माभिः सह संयोजिताः सन्ति तेषां कृते अपि साधुवादं विनिवेदयामि। अत्र मम अनुजकल्पाः मेदिनीपुर स्वयंशासित महाविद्यालयस्य संस्कृतविभागस्य विभागीयमुख्याः गिरिधारी पण्डा महोदयाः अपि संयोजिताः सन्ति। तत्र गोपालकृष्ण पाढी महोदया अस्माभिः सह संयोजिताः सन्ति। एतेषां कृते व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। केरल प्रदेशतः नारायण नम्बोदरी महोदयाः इमे सदैव अस्माभिः सह संयोजिताः सन्तः अस्माकम् उत्साहं वर्धयन्ति इति हेतुः तेषामपि साधुवादं ज्ञापयामि। भवन्तः जानन्ति संस्कृतजगति संस्कृत एक्सप्रेस त्वेन विख्याताः ये सन्ति सत्यनारायण आचार्य महोदयाः ते अपि प्रसिद्धाः विद्वांसः सन्ति। तत्र प्राचीनसाहित्ये तेषामपि अवदानं वर्तते। ते अपि प्राचीनकवीनां अर्वाचीनकवीनाम् उपरि कार्यं कुर्वन्ति कारयन्ति च इति हेतोः तेषामपि अत्र परिवारपक्षतः तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अत्र पूर्णचन्द्र पाढी महोदयः ये अस्माकम् अद्य आलोचकाः आसन् आधारपुरुषारूपेण आसन् ते बहु भवन् तेषां परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अस्माकं मातृकल्पः सावित्री सत्पथी महोदयाः संयोजिताः सन्ति। ते सदैव अस्माकम् उत्साहं प्रयच्छन्ति इति हेतोः तासामपि चरणकमलैः विनिवेदयामि। अपि च अस्माकं ये सभापतयः आसन् ते कार्यव्यस्तैः ते अपि समयम् आगत्य अस्माकं कृते आशीर्वचनं कार्यक्रमस्य उद्देश्यं ते प्रतिपादितवन्तः इति हेतोः तेषां चरणकमलैः कार्यक्रमः भविष्यति। अस्मिन् विषये सूचनां दातुम् अहम् अनुरुन्धे अस्माकं समन्वयकमहोदयम् आचार्यान् सरस्वतं ये पूर्णचंद्र पाड़ी महोदय नमो नमः। तत्र ज्योतिराज आचार्य नामधेय अपर कश्चन कवि वर्तते वा जो विनोदिनी विनोद व्यायोगस्य रचयिता अथवा तस्यापि स्थानं तत्रैव कलिकट महाविद्यालय मध्ये आसीत् इति मन्ये सः अपर
ज्योतिराज अथवा अयमेव ज्योतिराज। नहीं भिन्नः अस्ति। स ज्योतिराज आचार्य महोदयाः भिन्नाः। ज्योतिराज आचार्य महोदय तेषामपि बहुकृतयः वर्तन्ते। कविराज ज्योतिराज महोदयाः तेषां कविराज उपाधिः आसीत्। कविराज ज्योतिराज ज्योतिराजाचार्य तेपि तत्र स्तः इति मन्ये। अवश्य एते तु विंशशताब्द्यामेव आसन् इति मन्ये। तेषां पुत्र वर्तते इति मन्ये इदानीमपि। तस्य नाम ज्योतिराजाचार्य। अहं कथयामि। तस्यापि 24 काव्यानि। भारत काव्यं लिखितवन्तः। तत्र स्वाधीनतायाः अनन्तरं ते आगताः इति। स्वाधीनतायाः अनन्तरवर्ति अनन्तरमेव तेषाम् आगमनम् आसीत्। तत्र काव्यं लिखितं। तत्र ज्योतिराज आचार्य महोदयाः तेषां ज्योतिराज उपाधिनः अपि एकं। परन्तु एतेषां ज्योतिराज उपाधि तदा जातं यदा असौ तन्त्रसाधने सिद्धाः। अपि च अनन्तरम् एतेषाम् अन्तिमकाले केवलं वानप्रस्थरूपेण एव भवन्ति स्म। अतः एतस्य ज्योतिराज आचार्यस्य उपरि अपि व्याख्यानं भवेत्। बुद्धेश्वर महोदयाः विनिवेद्यन्ते एकस्य ज्योतिराज आचार्यस्य उपरि किमपि व्याख्यानं भवेत्। अस्तु, धन्यवादाः चर्चानिमित्तं। विद्वांसः अत्र चर्चां कृतवन्तः। अस्माकं आचार्य सुशांत कुमार राज महोदय, आचार्य सत्यनारायण आचार्य वर्यः, पूर्णचंद्र पाड़ी महोदय। वस्तुतः बहवः एव विद्वांसः सन्ति, कवयश्च सन्ति, येषां कृतीनाम् उपरि अद्यावधि गवेषणा न जाता। वयं तावत् अप्राणचेष्टां कुर्मः, यथा अनालोचित अध्यायानाम् एव अत्र आलोचनं भवतु। अस्तु, भवतां मतं स्वागतयोग्यं। वयं परवर्तिनि पर्याये अवश्यमेव करिष्यामः। इदानीम् अस्माकं ये पूर्णचंद्र पाठी महोदयाः, ये तु सम्यक्तया उत्कलस्य वरपुत्राणां वसुप्रहलाद महोदयानां कृतिषु कथं गवेषणाधारा भविष्यति ते सम्यक्तया एव प्रतिपादितवन्तः व्यासश्री परिवार। तदर्थमेव धन्यः प्रशांत कुमार मोहला महोदयानां संयोजनार्थं तेभ्यः अपि धन्यवादार्पणं क्रियते। इदानीं समयः सञ्जातः। आगामिनि भानुवासरे तु भारतस्य लब्धप्रतिष्ठः विद्वांसः ब्रह्मपुरवास्तव्यः अस्माकं परमप्रियगुरवः सर्वेषाम् अतिप्रियाः आचार्यः गणेश प्रसाद त्रिपाठी महोदयाः आगमिष्यन्ति। ते तु अनंत त्रिपाठी शर्मणां कृतिषु गवेषणाधारा इति विषयं मुररिकृत्य व्याख्यानं प्रदास्यन्ति। अतः अहम् अनुरुन्धे सर्वे वयं तत्रैव मिलित्वा पुनश्च उत्कलस्य संस्कृतमधुपश्यामः। इदानीं शान्तिपाठस्य कालः समागतः। अहं गोपालकृष्ण पाठिवर्यान् अनुरुन्धे शान्तिमन्त्रम् उपस्थापयति। वयमपि सर्वे मिलित्वा शान्तिमन्त्रम् उपस्थापयामः। पंडा महोदयाः न सन्ति, कार्यबाहुल्येन अन्यत्र सन्ति। सर्वे उद्घाटनं कुर्वन्तु। गोपालकृष्ण पाठी महोदयाः एव सम्प्रार्थ्यन्ते शान्तिमन्त्रम् उपस्थापयन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् भवेत्। जयतु भारतम, जयतु संस्कृतम, जयतु अनुसंधानम, जयतु व्यासायनम। स्मृतं वस्तुतः इदानीं यः कार्यक्रमः चलति अस्माकं गवेषणाधारायाः, तत्र तु गोपालकृष्ण पाठी महोदयाः एव अस्माकं परमश्रद्धेयः ज्येष्ठभ्रातरः भगीरथायमानाः वर्तन्ते। तेषां सहयोगेन तावत् इदानीं गवेषणाधारा चलति। अतः तेभ्यः महोदयेभ्यः अपि अन्तरतः धन्यवादं कार्तज्ञं च व्याहरामः। बलभद्रकर्ण किमपि वक्तुम् इच्छति वा?
अयमेव गवेषकः न भवति महोदय। गङ्गाधर विश्वविद्यालयस्य वदतु। न महोदय, सम्यक् अस्ति। आम्, अस्तु। तर्हि सर्वेभ्यो पुनः नमो नमः। मिलामः। इदानीं वयं गच्छामः।